अस्मद्गुरुभ्यो नमः। आदित्यहृदयं ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितिं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्य ब्रवीद्रामम् अगस्यो भगवान् ऋषिः। अगस्त्योवाच राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरेन्वत्सा समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शुभं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुज्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येषा तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दप्रजापतिः महेन्द्रोदरदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साज्यो अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यसविता सूर्या खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिदस्सहस्रार्ची सप्तसप्तन्मरीचिमान् तिमिरोर्मदनशम्भुः स्वस्ता मार्ताण्डं सुमान् हिरण्यगर्भशिशिरो स्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खशिशिरिनाशनः व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घनरुष्टिरपामित्रो विन्ध्यवीधिप्लवङ्गमः आतपीमण्डले मृत्युः पिङ्गळः सर्वतापनः रविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मान्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमाङ्गिरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्याय आदित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमुघ्नाय हिमघ्नाय शत्रुघ्नाय अमितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रिं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वाण्येषु रविप्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तयन् पुरुष कश्चिन्ना वसीदति राघव पूजयश्चैवमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जित्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तथागस्त्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवप्रियतात्मवान् आदित्यं प्रेक्ष्य जत्वा तु परं हर्षमवाप्नुवान् राचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य दृढोऽभवत् अधरवरवधन्निरीक्ष्य रामं मुदितमना परमं प्रहृष्यमाणः दिशचरपति संक्षियं विदित्वा सुरगणमध्यगतो वचस्वरेति। ఆదిత్యహృదయం సంపూర్ణం. రథసప్తమి రోజు ఎవరైతే ఈ ఆదిత్య హృదయాన్ని 11 సార్లు పారాయణ చేసుకుంటారో తప్పక ఆరోగ్యం సిద్ధిస్తుందని మన శాస్త్రం చెబుతోంది.